नमो नमः। एकादशकक्ष्यायाः ऋतिका प्रथमः भागः इति संस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं ऋतिका इति एकादशकक्ष्यायाः तृतीयपाठस्य प्रथमं भागं पठामः। पाठस्य नाम अस्ति शीलम् एतत् प्रशस्यते इति। अत्र पदत्रयम् अस्ति। प्रथमं शीलं, द्वितीयम् एतत्, तृतीयञ्च प्रशस्यते इति। सम्प्रति शब्दार्थान् पश्यामः। शीलम् इत्यत्र शील नपुंसकलिङ्ग प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् स्वभावः, सच्चरित्रम्, सज्जनता इति। एतत् इति सर्वनाम नपुंसकलिङ्ग शब्दः प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् इदम् इत्यर्थः। प्रशस्यते इत्यत्र प्र उपसर्गः शंस् धातुः कर्मवाच्ये लट् लकारस्य प्रथमपुरुषस्य एकवचनरूपम् अस्ति, अर्थात् प्रशंसा क्रियते इत्यर्थः। अस्य शीर्षकस्य भावार्थः अस्ति सच्चरित्रस्य, सज्जनतायाः च प्रशंसा सर्वत्र भवति। अत्र पाठस्य आरम्भे एका भूमिका दत्ता अस्ति। वयं तां भूमिकां पठामः। सुभाषितानि संस्कृतभाषायाः रत्नानि सन्ति। सुष्ठु भाषितम् इति सुभाषितम्। लघुकलेवराणि अपि एतानि सुभाषितानि भावदृष्ट्या महान्तम् अर्थम् उद्वहन्ति। व्यावहारिके जीवने एतेषां सुवचनानां विशिष्टं महत्त्वम् अस्ति। नैराश्ये एतानि प्रेरकाणि प्रेरणारूपेण कार्यं कुर्वन्ति। लोकाचारं, व्यवहारज्ञानं च प्रदाय जीवनपथं परिष्कुर्वन्ति। जीवनस्य पथि एतानि पाथेयम् इव अस्माकं हितं रचयन्ति। अधुना पठिष्यामः कानिचित् एतानि सुन्दराणि हितकराणि सुभाषितानि अस्मिन् पाठे। अत्र कांश्चित् शब्दार्थान् बोधयामः। उद्वहन्ति। अत्र उत् उपसर्गः वः धातोः लट् लकारस्य प्रथमपुरुषस्य बहुवचनान्तरूपं विद्यते, अर्थात् प्रकटयन्ति इति। सुवचनानाम् इत्यत्र सुवचन अकारान्त नपुंसकलिङ्ग शब्दः षष्ठी विभक्तौ बहुवचनान्ते च विद्यते, अर्थात् सुकथनानाम् इति भावः। नैराश्यै इत्यत्र नैराश्य अकारान्त नपुंसकलिङ्गे सप्तमी विभक्तौ एकवचनान्तरूपं विद्यते, अर्थात् निराशायाः समये अथवा काले इति भावः। प्रेरकाणि इत्यत्र प्रेरक अकारान्त नपुंसकलिङ्गे प्रथमा विभक्तौ बहुवचनान्तरूपं विद्यते, अर्थात् प्रेरणादायकानि इति। परिष्कुर्वन्ति इत्यत्र परि उपसर्गः क्रि धातोः लट् लकारस्य प्रथमपुरुष बहुवचनान्तम् अस्ति। परिष्कारं कुर्वन्ति इति भावार्थः। रचयन्ति इत्यत्र रच् धातोः लट् लकारस्य प्रथमपुरुषस्य बहुवचनान्तं विद्यते। निर्माणं कुर्वन्ति इत्यर्थः। अधुना पाठेऽस्मिन् प्रदत्तानां श्लोकानां वाचनं कुर्मः। भवन्तः अपि अनुवदन्तु। तृतीयः पाठः। शीलम् एतत् प्रशस्यते। सम्भोजनं संकथनं सम्प्रीतिश्च परस्परं ज्ञातिभिः सह कार्याणि न विरोधः कदाचन। चक्षुषा मनसा वाचा कर्मणा च चतुर्विधं प्रसादयति यो लोकं तं लोकोऽनुप्रसीदति। आशायाः ये दासास्ते दासाः सर्वलोकस्य
आशा येषां दासी तेषां दासाय ते लोकः। क्षणे रुष्टाः क्षणे तुष्टा रुष्टास्तुष्टा क्षणे क्षणे अव्यवस्थितचित्तानां प्रसादोऽपि भयङ्करः। यथा भूमिः तथा तोयं यथा बीजं तथाङ्कुरः यथा देशः तथा भाषा यथा राजा तथा प्रजा। कराविव शरीरस्य नेत्रयोरिव पक्ष्मणि अविचार्य प्रियं कुर्यात् तन्मित्रं मित्रमुच्यते। आरभन्तेऽल्पमेवाज्ञाः कामं व्यग्राः भवन्ति च महारम्भाः कृतधियस्तिष्ठन्ति च निराकुलाः। यः पठति लिखति पश्यति परिपृच्छति पण्डितानुपाश्रयति तस्य दिवाकरकिरणैः नलिनीदलमिव विकास्यते बुद्धिः। अद्रोहः सर्वभूतेषु कर्मणा मनसा गिरा अनुग्रहश्च दानञ्च शीलमेतत् प्रशस्यते। अस्तु, साम्प्रतं श्लोकानां विवरणं कुर्मः। आदौ प्रथमं श्लोकं पश्यन्तु। सम्भोजनं संकथनं सम्प्रीतिश्च परस्परं ज्ञातिभिः सह कार्याणि न विरोधः कदाचन। अयं श्लोकः विदुरनीतिः इति ग्रन्थात् गृहीतः। इदानीं श्लोकस्य पदच्छेदं कुर्मः। सम्भोजनं संकथनं सम्प्रीतिः च परस्परं ज्ञातिभिः सह कार्याणि न विरोधः कदाचन। इदानीम् अन्वयं पश्यामः। ज्ञातिभिः सह सम्भोजनं संकथनं सम्प्रीतिः च कार्याणि परस्परं विरोधः कदाचन न कर्तव्यः। अधुना शब्दार्थान् पश्यामः। ज्ञातिभिः इत्यत्र ज्ञाति इति इकारान्तस्त्रीलिङ्गशब्दः तृतीया विभक्तेः बहुवचनम् अस्ति, अर्थात् सम्बन्धिभिः इति। सह इति अव्ययपदम् अस्ति, अर्थात् साकम् इति। सम्भोजनम् इत्यत्र सम्भोजन इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् मिलित्वा भोजनम् इति भावः। संकथनम् इत्यत्र संकथन इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तेः एकवचनम् अस्ति, परस्परं प्रेम्णा कथनोपकथनम् इत्यर्थः। सम्प्रीतिः इत्यत्र सम्प्रीति इति इकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् अनुरागः अथवा सद्भावना इति। कार्याणि इत्यत्र कृ धातुः ण्यत् प्रत्ययः कार्य इति अकारान्तनपुंसकलिङ्ग प्रथमा विभक्तेः बहुवचनान्तम् अस्ति, अर्थात् करणीयानि इति। परस्परम् इति अव्ययपदम् अस्ति, अर्थात् अन्योन्यम् इति। विरोधः इत्यत्र विरोध इति अकारान्त पुंलिङ्गशब्दः प्रथमा विभक्तेः एकवचनम्, अर्थात् विद्वेषः अथवा अनुचितः संवादः इति। कदाचन इति कदापि इत्यर्थे अव्ययपदम् अस्ति। अस्य श्लोकस्य भावार्थं पश्यामः। सम्बन्धिभिः सह परस्परं मिलित्वा भोजनं करणीयम्, कथोपकथनं करणीयम्, अनुरागः अपि करणीयः। सम्बन्धिभिः सह परस्परं विरोधः कदापि न करणीयः। एतस्मिन् सन्दर्भे ऋग्वेदे अपि उक्तम्,
संगच्छध्वं संवदध्वं संवो मनांसि जानताम् इति भावः। सम्प्रति प्रश्नोत्तरमाध्यमेन भावावबोधनम् अवगच्छामः। ज्ञातिभिः अर्थात् सम्बन्धिभिः सम्बन्धिभिः सह किं किं करणीयम्? सम्बन्धिभिः सह सम्प्रीतिः, सम्भोजनं, संकथनं च करणीयम्। सम्भोजनम् इत्यनेन कः अभिप्रायः अस्ति? सम्भोजनम् इत्यनेन मिलित्वा भोजनम् इति अभिप्रायः अस्ति। संकथनम् इत्यनेन कः अभिप्रायः अस्ति? संकथनम् इत्यनेन परस्परं सम्यक् कथनोपकथनम् अर्थात् वार्तालापः इति अभिप्रायः अस्ति। सम्प्रीतिः इत्यनेन कः आशयः अस्ति? सम्प्रीतिः इत्यनेन अनुरागः इति आशयः अस्ति। सम्बन्धिभिः सह कः न कर्तव्यः? सम्बन्धिभिः सह विरोधः न कर्तव्यः। विरोधः इत्यनेन कः अभिप्रायः अस्ति? विरोधः इत्यनेन विद्वेषः अथवा अनुचितः संवादः इति अभिप्रायः अस्ति। सम्बन्धिभिः सह कथं विरोधः न कर्तव्यः? सम्बन्धिभिः सह परस्परं विरोधः न कर्तव्यः। सम्बन्धिभिः सह परस्परं विरोधः कदा न कर्तव्यः? सम्बन्धिभिः सह परस्परं विरोधः कदापि न कर्तव्यः। अधुना द्वितीयं श्लोकं पश्यन्तु। चक्षुषा मनसा वाचा कर्मणा च चतुर्विधं प्रसादयति यो लोकं तं लोको नुप्रसीदति। अयं श्लोकः अपि विदुरनीतिः इति ग्रन्थात् गृहीतः। अधुना अस्य श्लोकस्य पदच्छेदं कुर्मः। चक्षुषा मनसा वाचा कर्मणा च चतुर्विधं प्रसादयति यः लोकं तं लोकः अनुप्रसीदति। अन्वयं कुर्मः। यः चक्षुषा मनसा वाचा कर्मणा च लोकं चतुर्विधं प्रसादयति लोकः तम् अनुप्रसीदति। अधुना शब्दार्थान् पश्यामः। यः इति यद् दकारान्त सर्वनाम पुंलिङ्गे प्रथमा विभक्तेः एकवचनान्तरूपं विद्यते, अर्थात् जनः अथवा मनुष्यः इति भावः। चक्षुषा इत्यत्र चक्षुष् शकारान्त नपुंसकलिङ्ग शब्दः तृतीया विभक्तेः एकवचनम् अस्ति, अर्थात् नेत्रेण इति। मनसा इत्यत्र मनस् सकारान्त नपुंसकलिङ्ग शब्दः तृतीया विभक्तेः एकवचनम् अस्ति, अर्थात् चित्तेन हृदयेन वा इति। वाचा इत्यत्र वाच् चकारान्त स्त्रीलिङ्ग शब्दः तृतीया विभक्तेः एकवचनम् अस्ति, अर्थात् वाण्या इत्यर्थः। कर्मणा इत्यत्र कर्मन् नकारान्त नपुंसकलिङ्ग शब्दः तृतीया विभक्तेः एकवचनम् अस्ति, अर्थात् कार्येण इत्यर्थः। लोकम् इत्यत्र लोक इति अकारान्त पुंलिङ्ग शब्दः द्वितीया विभक्तेः एकवचनम् अस्ति, अर्थात् संसारम् अथवा जगत्। चतुर्विधम् इत्यत्र चतुर्विध इति अकारान्त नपुंसकलिङ्ग शब्दः प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् चतुर्भिः प्रकारैः अथवा प्रकारचतुष्टयम्। प्रसादयति इत्यत्र प्र उपसर्गः सद् धातुः णिच् प्रत्ययः लट् लकारस्य प्रथमपुरुषस्य एकवचनम् अस्ति, अर्थात् प्रसन्नं करोति। लोकः इत्यत्र लोक इति अकारान्त पुंलिङ्ग शब्दः प्रथमा विभक्तेः एकवचनान्तम् अस्ति, अर्थात् संसारः इति। तम् अर्थात् मनुष्यम् इति भावः। अनुप्रसीदति इत्यत्र अनु प्र उपसर्गौ सद् धातुः लट् लकारस्य प्रथमपुरुषस्य एकवचनम् अस्ति, अर्थात् अनुग्रहं करोति। अस्य श्लोकस्य भावार्थः अस्ति
यः पुरुषः यत्किमपि चक्षुषा मनसा वाचा कर्मणा च अर्थात चतुर्भिः प्रकारैः लोकाय ददाति तस्य कृते अयं लोकः अपि प्रत्यर्पयति तत्पश्चात् अयं लोकः अपि तं प्रसन्नं करोति। अधुना प्रश्नोत्तरमाध्यमेन भावम् अवगच्छामः। प्रसादयति अर्थात् प्रसन्नं करोति। यः इति सर्वनामपदं कस्य कृते प्रयुक्तम्? यः इति सर्वनामपदं मनुष्यस्य कृते प्रयुक्तम्। कः प्रसन्नं करोति? मनुष्यः प्रसन्नं करोति। मनुष्यः कं प्रसन्नं करोति? मनुष्यः लोकं प्रसन्नं करोति। मनुष्यः लोकं कतिविधं प्रसन्नं करोति? मनुष्यः लोकं चतुर्विधं प्रसन्नं करोति। चत्वारः विधाः के सन्ति? चत्वारः विधाः चक्षुषा मनसा वाचा कर्मणा च सन्ति। अनुप्रसीदति अर्थात तत्पश्चात् प्रसन्नं करोति। कः अनुप्रसीदति? संसारः अनुप्रसीदति। तम् इति सर्वनामपदं कस्य कृते प्रयुक्तम्? तम् इति सर्वनामपदं मनुष्यस्य कृते प्रयुक्तम्। संसारः कम् अनुप्रसीदति? यः चक्षुषा मनसा वाचा कर्मणा च लोकं प्रसन्नं करोति तं मनुष्यम् अयं संसारः अनुप्रसीदति। अग्रिमः श्लोकः अस्ति आशायाः ये दासास्ते दासाः सर्वलोकस्य आशा येषां दासी तेषां दासायते लोकः। कवितामृतकूपः इति ग्रन्थात् गृहीतः अयं श्लोकः। इदानीं पदच्छेदं कुर्मः। आशायाः ये दासाः ते दासाः सर्वलोकस्य आशा येषां दासी तेषां दासायते लोकः। सम्प्रति अन्वयं पश्यामः। ये आशायाः दासाः ते सर्वलोकस्य दासाः भवन्ति। आशा येषां दासी लोकः तेषां दासायते। अधुना शब्दार्थान् पश्यामः। ये इत्यत्र यद् दकारान्त सर्वनाम पुंलिङ्ग शब्दः प्रथमा विभक्तेः बहुवचनम् अस्ति अर्थात् जनाः इति भावः। आशायाः इत्यत्र आशा इति आकारान्त स्त्रीलिङ्ग शब्दः षष्ठी विभक्तेः एकवचनान्तम् अस्ति अर्थात् इच्छायाः इति। दासाः इत्यत्र दास इति अकारान्त पुंलिङ्ग शब्दः प्रथमा विभक्तेः बहुवचनम् अस्ति अर्थात् भृत्याः अथवा सेवकाः इति। ते अर्थात् जनाः इति। सर्वलोकस्य इत्यत्र सर्वलोक इति अकारान्त पुंलिङ्ग शब्दस्य षष्ठी विभक्तेः एकवचनम् अस्ति अर्थात् संसारस्य इति। आशा इत्यत्र आशा इति आकारान्त स्त्रीलिङ्ग शब्दस्य प्रथमा विभक्तेः एकवचनान्तम् अस्ति अर्थात् आकाङ्क्षा अथवा इच्छा इति। येषाम् इत्यत्र यद् इति दकारान्त पुंलिङ्ग शब्दः षष्ठी विभक्तेः बहुवचनान्तम् अस्ति अर्थात् जनानाम् इति भावः। दासी इत्यत्र दासी ईकारान्त स्त्रीलिङ्ग शब्दः प्रथमा विभक्तेः एकवचनम् अस्ति अर्थात् सेविका। लोकः अर्थात् संसारः इति। तेषाम् अर्थात् तेषां जनानाम् इत्यर्थः। दासायते अर्थात् दासः इव आचरति इत्यर्थः। श्लोकस्य भावार्थः अस्ति ये इच्छानां दासाः भवन्ति ते संसारस्य अपि दासाः भवन्ति परन्तु ये जनाः इच्छाः वशीकृत्य कार्यं कुर्वन्ति तेभ्यः जनेभ्यः अयं लोकः दासवत् अस्ति। अधुना प्रश्नोत्तरमाध्यमेन भावम् अवगच्छामः। भवन्ति अर्थात् सन्ति,
ते इति सर्वनामपदं केषां कृते प्रयुक्तम्? ते इति सर्वनामपदं जनानां कृते प्रयुक्तं। के भवन्ति? जनाः भवन्ति। जनाः कीदृशाः भवन्ति? जनाः दासाः भवन्ति। दासाः इत्यनेन कः अभिप्रायः अस्ति? दासाः इत्यनेन भृत्याः अथवा सेवकाः इति अभिप्रायः अस्ति। जनाः कस्य दासाः भवन्ति? जनाः संसारस्य दासाः भवन्ति। के जनाः संसारस्य दासाः भवन्ति? ये आशायाः दासाः सन्ति ते एव संसारस्य दासाः भवन्ति। आशायाः इत्यनेन कः अभिप्रायः अस्ति? आशायाः अर्थात् इच्छायाः इति अभिप्रायः अस्ति। लोकः कैः सह दासवत् आचरति? ये आशायाः दासाः सन्ति लोकः तैः सह दासवत् आचरति। अयं लोकः केषां जनानां कृते दासवत् अस्ति? आशा येषां जनानां दासी अस्ति तेषां जनानां कृते अयं लोकः अपि दासवत् अस्ति। दासी इत्यनेन कः भावः अस्ति? दासी इत्यनेन भावः सेविका इति अस्ति। अग्रिमः श्लोकः अस्ति क्षणे रुष्टाः क्षणे तुष्टा रुष्टास्तुष्टा क्षणे क्षणे अव्यवस्थितचित्तानां प्रसादोऽपि भयङ्करः। पदच्छेदं कुर्मः। क्षणे रुष्टाः क्षणे तुष्टा रुष्टाः तुष्टाः क्षणे क्षणे अव्यवस्थितचित्तानां प्रसादः अपि भयङ्करः। अन्वयं पश्यामः। ये क्षणे रुष्टाः क्षणे च तुष्टाः भवन्ति क्षणे क्षणे च रुष्टाः तुष्टाः भवन्ति तेषाम् अव्यवस्थितचित्तानां प्रसादः अपि भयङ्करः भवति। ये अर्थात् ये जनाः इति क्षणे इत्यत्र क्षण इति अकारान्त पुंलिङ्ग सप्तमी विभक्तेः एकवचनम् अस्ति। अर्थात् निमेषे मुहूर्ते वा इति। रुष्टाः इत्यत्र रुष् धातुः क्त प्रत्ययः रुष्ट इति अकारान्त पुंलिङ्ग शब्दः प्रथमा विभक्तेः बहुवचनम् अस्ति। अर्थात् क्रोधयुक्ताः इति। तुष्टाः इत्यत्र तुष् धातुः क्त प्रत्ययः तुष्ट इति अकारान्त पुंलिङ्ग शब्दः प्रथमा विभक्तेः बहुवचनम् अस्ति। अर्थात् प्रसन्नाः अथवा सन्तोषयुक्ताः। तेषाम् इति तद् इति दकारान्त सर्वनाम पुंलिङ्ग शब्दः प्रथमा विभक्तेः बहुवचनान्तम् अस्ति। अर्थात् जनानाम् इति भावः। अव्यवस्थितचित्तानाम् इत्यत्र वि अव उपसर्गौ स्था धातुः क्त प्रत्ययः अव्यवस्थित चित् धातुः क्त प्रत्ययः अव्यवस्थित चित्त इति अकारान्त पुंलिङ्ग शब्दः षष्ठी विभक्तेः बहुवचनम् अस्ति। अर्थात् अस्थिर मनसाम्। प्रसादः इत्यत्र प्र उपसर्गः सद् धातुः घञ् प्रत्ययः प्रसाद इति अकारान्त पुंलिङ्ग शब्दः प्रथमा विभक्तेः एकवचनम् अस्ति। अर्थात् अनुग्रहः अथवा प्रसन्नता इति। अपि इति निश्चयार्थबोधकम् अव्ययपदम् अस्ति। भयङ्करः इत्यत्र भयं पूर्वपदं क्रि धातुः अण् प्रत्ययः भयङ्कर इति अकारान्त पुंलिङ्ग शब्दः प्रथमा विभक्तौ एकवचनम् अस्ति। अर्थात् भयानकः कष्टदायकः इति। भावार्थम् अपि अवगच्छामः। ये क्षणमात्रे क्रोधयुक्ताः भवन्ति क्षणमात्रे च प्रसन्नाः भवन्ति। अर्थात् क्षणे क्षणे क्रोधयुक्ताः प्रसन्नाः च भवन्ति तेषां जनानां मानसिकस्थितिः स्थिरा न भवति। अतः अस्थिरमनसां जनानाम् उपकारः अपि
कष्टदायकः भवति। सम्प्रति प्रश्नोत्तरमाध्यमेन भावावबोधनं पश्यामः। भवन्ति ये इति सर्वनामपदं केषां कृते प्रयुक्तं? ये इति सर्वनामपदं जनानां कृते प्रयुक्तं। जनाः कीदृशाः भवन्ति? जनाः क्रोधयुक्ताः प्रसन्नाः च भवन्ति। जनाः कदा क्रोधयुक्ताः प्रसन्नाः च भवन्ति? जनाः क्षणमात्रे क्रोधयुक्ताः क्षणमात्रे च प्रसन्नाः भवन्ति। ये जनाः क्षणमात्रे क्रोधयुक्ताः क्षणमात्रे च प्रसन्नाः भवन्ति तेषां जनानां मानसिकस्थितिः कथं भवति? ये जनाः क्षणमात्रे क्रोधयुक्ताः क्षणमात्रे च प्रसन्नाः भवन्ति तेषां जनानां मानसिकस्थितिः अव्यवस्थितचित्तवत् भवति। अव्यवस्थितचित्तानाम् इत्यनेन कः भावः अस्ति? अव्यवस्थितचित्तानाम् इत्यनेन अस्थिरमनसाम् इति भावः अस्ति। के जनाः अव्यवस्थितमनसः भवन्ति? ये क्षणे क्षणे रुष्टाः तुष्टाः च भवन्ति ते जनाः अव्यवस्थितमनसः भवन्ति। कीदृशानां जनानाम् उपकारः अपि कष्टदायकः भवति? अस्थिरमनसां जनानाम् उपकारः अपि कष्टदायकः भवति। अव्यवस्थितचित्तानाम् इत्यत्र कः समासः अस्ति? अव्यवस्थितचित्तानाम् इत्यत्र बहुव्रीहि समासः अस्ति। एतावता अस्माभिः ऋतिका इति पाठ्यपुस्तकस्य तृतीयपाठस्य प्रथमः भागः पठितः। अग्रिमे द्वितीये भागे पुनः मिलामः। धन्यवादः।